ओम श्रीगुरुभ्यो नमः। हरि ओम्। प्राक्कक्षायां वाक्यस्य स्तुतिरक्षकत्वम् इत्यंशः समर्थितः आसीत्। तत्र यजमानपदेनैव प्राशस्त्यं लक्षिताम् इत्यत्र मतभेदादि प्रदर्शितं तन्न सम्भवति इत्यंशः पूर्वनिरूपितः। तस्य इदानीं व्याख्यानम् यजमानपदमेव प्राशस्त्यलक्षकम् इति शङ्कते न चेति। पूर्वं वाक्यं प्राशस्त्यलक्षकमित्यासीत्, इदानीं पदमेव लक्षकं भवतु इत्येव। एवं न चैवम् इत्यत्र एवं यजमानपदेन गौणवृत्त्या प्रतिपादितस्य अर्थस्य अस्त्याख्यातार्थान्वयस्वीकारे न चैवम् इत्यत्र एवम् इत्यस्य एवम्। यजमानपदेन गौणवृत्त्या प्रतिपादितः अर्थः अस्ति कार्यकारित्वम् इत्यादि, तस्य अस्त्याख्यातार्थान्वयः स्वीकृतः एवं स्वीकारे इत्येवम्। एवं पश्चादपि इति गौणवृत्त्याश्रयणेन अवान्तरशाब्दबोध अनन्तरमपि प्रथमतः गौणवृत्त्याश्रयणं भवतु, स्वकार्यकारित्वमित्यादिकं स्वीक्रियतां, तथापि तदुत्तरकाले अवान्तरशाब्दबोधः अपि भवतु। तादृश अवान्तरशाब्दबोधादनन्तरमित्यर्थः। अयमर्थः गौणवृत्त्या यजमानपदाल् लब्धस्य अर्थस्य अर्थस्य प्रस्तरस्य च अस्त्याख्यातार्थे अन्वयः इत्येवम्। अनन्तरं यजमानः प्रस्तरः इति समुदाये लक्षणाश्रयणेन लब्धस्य प्राशस्त्यस्य साधनविधौ अन्वयः इति भवता प्रतिपादितम्। प्रथमतः गौणवृत्त्या यजमानपदेन कश्चन अर्थः लभ्यते, यजमानवृत्तिकार्यकारित्वसजातीयकार्यकारित्ववत् इत्यंशः अर्थः लभ्यते। तस्यापि एवञ्च प्रस्तरस्यापि अस्त्याख्यातार्थे अन्वयः स्वीक्रियते। अनन्तरं यजमानः प्रस्तरः इति समुदाये कश्चित् बोधो जातः, अवान्तरवाक्यार्थबोधो जातः। तदुत्तरकाले समुदाये नाम वाक्ये लक्षणाश्रयणेन प्राशस्त्यं स्वीक्रियते, प्राशस्त्यं लक्ष्यते। अतः लब्धस्य प्राशस्त्यस्य साधनविधौ अन्वयः इति भवता पूर्वं प्रतिपादितं सिद्धान्तिना, तन्न युक्तम्। अवान्तरशाब्दबोध अनन्तरमपि यजमानपदेनैव प्राशस्त्यवान् लक्ष्यते। अवान्तरशाब्दबोधो जातः, वाक्येन लक्षणे इति किमर्थं स्वीक्रियते, पदेनैव लक्ष्यताम्। यजमानपदेनैव प्राशस्त्यवान् लक्ष्यते, तस्य प्रस्तरस्य च अध्याः कृत अर्थे एव अन्वयः स्वीक्रियते लाघवात्, न तु विधौ। तर्हि यजमानपदेन अवान्तरशाब्दबोधादनन्तरं प्राशस्त्यलक्षणा स्वीक्रियते। कस्यच प्राशस्त्यस्य अस्त्याख्यातार्थे एव अन्वयः भवतु, परस्परमन्वयः अपि मास्तु, अस्त्याख्यातार्थे एव अन्वयः भवतु, प्रस्तरस्यापि तत्रैव भवतु। तथापि इत्येव भवतु। पार्ष्टिकबोधवेलायां प्रशस्तः प्रस्तरः इत्येवं बोधः सम्पादयितुं शक्यते इति विधो इति मास्तु। प्राशस्त्यवतः प्रस्तरस्य परस्परान्वयः पार्ष्टिकः एव इत्यपि प्रतिपादयितुं शक्यते किल। विध्यर्थवादिनोश्च वाक्यैकवाक्यता एव। तर्हि विधेः अर्थवादस्य च कथं सम्बन्धः इति चेत् वाक्यैकवाक्यतया एव सम्बन्धः भवतु इति एकः पक्षः। यद्वा बोधद्वयं न स्वीक्रियते। प्रथमपक्षे तावत् बोधद्वयमासीत्। प्राथमिकः अवान्तरशाब्दबोधः गौणीवृत्त्याश्रयणादनन्तरं, पुनः लक्षणाश्रयणादनन्तरं प्राशस्त्यविषयकबोधः अन्यादृशः, एवं बोधद्वयमासीत्। अतः तन्मास्तु। न यद्वा बोधद्वयं न स्वीक्रियते, तर्हि कथं? प्रथमतः एव गौणगर्भां स्तुतिलक्षणां यजमानपदे स्वीकृत्य तदर्थस्य अध्याहृताख्यातार्थे अन्वयः कल्प्यते। प्रथमतः एव वा किं भवतु, गौणगर्भा स्तुतिलक्षणा स्वीक्रियते, नाम गौणी तदुत्तरकाले अव्यवहितोत्तरकाले स्तुतौ च लक्षण इत्येवम्। अतः गौणगर्भितलक्षणा इत्येवं यजमानपदे स्वीकृत्य तदर्थस्य अध्याहृताख्यातार्थे अन्वयः कल्प्यते। तदर्थस्य इदानीम् एवं कल्पितः यः अर्थः अस्ति, लब्धः गौणीगर्भलक्षणया लब्धः यः अर्थः, तस्य अस्त्याख्यातार्थे एव अन्वयः कल्प्यते, अनुपपत्तिर्नास्ति। अत्रापि विधावन्वयः मास्तु।
अस्त्याख्यातार्थेव अन्वयः भवतु विधौ अन्वयः मास्तु। अतः लाघवात् वदुक्तमेव युक्तम् इति तदेतदुपपादयति यजमानपदे नैवेति। यजमानपदेनैव लक्षणा भवतु इत्येवम्। यजमानपदे गौणीगर्भाम् इत्यादि अंशः यः उक्तः सः यजमानपदे नैव अत्र उपरि अस्ति यजमानपदे नैव प्राशस्त्यवन्तं रक्षयित्वा इत्यादि पक्षद्वयमपि एव शब्देन यजमानः प्रस्तरः इति वाक्यस्य व्यावृत्तिः पदेनैव लक्ष्यते वाक्येन लक्षणा मास्तु। प्रथमतः तत्पदे गौणवृत्तिराश्रिता पश्चादपि तत्रैव लक्षणाश्रयणं युक्तो न तु समुदाये इति भावः। किमर्थं वाक्यस्य लक्षणे इति मास्तु प्रथमतः क्व लक्षणा स्वीकृता यजमानपदे लक्षणा गौणी स्वीकृता प्रथमतः यजमानपदे गौणी स्वीकृता चेत् लक्षणा अपि यजमानपदे एव भवतु किमर्थं समस्तस्य अन्यथाकरणं क्रियते इत्येवं तस्य लक्ष्यस्य प्राशस्त्यवतः तस्य पार्ष्ठिकान्वये लभ्येति प्राशस्त्यवान्यः लक्ष्यते तस्य अस्य परस्परसम्बन्धाङ्गीकारेण इत्यत्र सम्बन्धः तस्य परस्परसम्बन्धाङ्गीकारेण इत्येवम् तथा च तयोः अभेदप्रतीतिरुपपन्ना इति भावः अभेदप्रतीतिः सुलभतया उपपादयितुं शक्यते इत्येवम् उभयान्वयः प्राशस्त्यवतः प्रस्तरस्य च अन्वयः उभयान्वयः भवतु इत्यत्र प्राशस्त्यवतः प्रस्तरस्य च अन्वयः भवत्विति लक्ष्यार्थस्य विधावन्वयः मास्तु इत्याशय इत्येवम् इतोपि लाघवादाः पूर्वमेव इति पूर्वमेव यजमानपदे इति द्वितीयः पक्षः अत्र इतोपि लाघवमस्ति प्रथमतः गौणवृत्तेः अनन्तरं तत्रैव लक्षणायाश्च आश्रयणेन प्रथमः कल्पः अत्र तु प्रथमतः एव वृत्तिद्वयं स्वीकृत्य एकः एव शाब्दबोधः अङ्गीक्रियते इति ततो लाघवमिति भावः ಅಂದರೆ वृत्तिद्वयविरोधः अस्ति प्रथमपक्षे किमर्थं प्रथमतः गौणवृत्तिः स्वीकृता अनन्तरं अवान्तरशाब्दबोधः सम्पादितः अनन्तरं पुनः लक्षणाम् आश्रित्य द्वितीयः शाब्दबोधः सम्पाद्यते इत्येवमस्ति स्थितिः अतः वृत्ते च शाब्दबोधे पुनः वृत्त्यन्तरस्वीकारे वृत्तिद्वयविरोधः भवति इति अस्ति एकस्य पदस्य वृत्तिद्वयं स्वीकर्तुं न शक्यते इति अतः प्रथमतः एव वृत्तिद्वयं स्वीकृत्य इदानीं वृत्ते शाब्दबोधे सम्पन्ने वृत्तिद्वयं दोषापादकं भवति शाब्दबोधात् पूर्वमेव यदि वृत्तिद्वयं स्वीक्रियते तथा सति दोषो नास्ति अतः प्रथमतः एव वृत्तिद्वयं स्वीकृत्य एकः एव शाब्दबोधः अङ्गीक्रियते इति ततः लाघवं पूर्वं शाब्दबोधद्वयमित्यासीद् वृत्तिद्वयविरोधः इदानीं तत्र शाब्दबोधद्वयं नास्ति एकः एव शाब्दबोधः वृत्तिद्वयमस्ति चेदपि सः विरोधापादको नास्ति इत्येवं गौणीगर्भां स्तुतिलक्षणामिति गौणीगर्भां स्तुतिलक्षणाम् अङ्गीकृत्य इति तथा च यजमानकार्यकारित्वसमानजातीयकार्यकारित्वप्रयोज्य प्राशस्त्यवान् यजमानपदार्थः गौणी अपि अस्ति स्तुतिः अपि वर्तते यजमानकार्यकारित्वसजातीयकार्यकारित्वपर्यन्तं गौण्याः व्यापारः तत्प्रयोज्य प्राशस्त्यवान् इत्येतत् लक्षणायाः व्यापारः इत्येवम् इति यजमानपदार्थः अतः गौणीगर्भलक्षणा अस्ति तदन्वयेति आख्यातार्थान्वयेत्यर्थः तदन्वयोपपत्तेः नाम लक्षणामङ्गीकृत्य आख्यातार्थे अन्वयः उपपादयितुं शक्यते आख्यातमपि अस्ति इति अध्याहृत अस्त्याख्यातार्थः एव इत्येवम् एक एव इति गौण्या प्राथमिकः अवान्तरबोधः ततः लक्षणया अन्यः बोधः प्रथमकल्पे अत्र त्वेकः एव शाब्दबोधः इति भावः असकृदस्माभिर्दृष्टः एव अस्ति वा शब्दः पक्षान्तरसूचकः अत्र एकः एव वा इत्यस्ति सः पक्षान्तरद्योतनार्थः अस्ति इत्येवं पूर्वपक्षे स्वाशयं विषयदेयति कृतमिति अलमित्यर्थः कृतं मत्वर्थलक्षणे यत् कृतमित्यस्य अलमित्यर्थः मास्तु विध्यन्वयः इति भावः विध्यर्थवादयोः कथमन्वयः इति चेत् वाक्यैकवाक्यतया इति पूर्वपक्षी वदति तत्र उच्यते विध्यर्थवादयोः वाक्यैकवाक्यतया अन्वयः इत्याह वाक्येति वाक्यैकवाक्यतया तदाकाङ्क्षितपूर्णोपपत्तेः इत्यस्ति तदाकाङ्क्षितेति विधिनिषेधापेक्षित
द्वेष उत्साह अपनयनस्य अर्थवादापेक्षितप्रयोजनस्य च पूर्णोपपत्तेः। एवं कथम् आकाङ्क्षा पूर्णमिति चेत् विधिनिषेधयोः द्वेषोत्साहः अपनयनम् अपेक्षते। विधेः प्रवृत्तिसम्पादनार्थं द्वेषापनयनम् अपेक्षते, निषेधस्य निवृत्तिसम्पादनार्थम् उत्साह अपनयनम् अपेक्षते इत्येवम्। अतः विधिनिषेधयोः काचन अपेक्षा अस्ति। अर्थवादस्य मम प्रयोजनं किमित्येवं प्रयोजनाकाङ्क्षा अस्ति इत्येवम् उभयोः आकाङ्क्षानुरोधेन परस्परं सम्बन्धः अस्माभिः कल्पयितुं शक्यते इति पूर्णोपपत्तेरित्यर्थः। वाक्यैकवाक्यतयैव इत्येव शब्देन पदैकवाक्यतायाः वाक्यैकवाक्यतयैव अन्वयोपपत्तेः इत्येवम्। एकवाक्यतयैव तदाकाङ्क्षा पूर्णोपपत्तेः इत्यत्र एव शब्देन पदैकवाक्यता वार्यते। तथा च एतादृशः प्रशस्तः प्रस्तरः बर्हिरुपरि स्थापयितव्यः इत्यर्थः सिद्ध्यति। तादृश यजमानकार्यकारित्व सजातीयकार्यकारित्वप्रयुज्य प्राशस्त्यवान्यः प्रस्तरः सः बर्हिषः उपरि साधनीयः इत्येवं रीत्या तत्र वाक्यैकवाक्यतः शब्दबोधो भवति इत्येवम् अर्थः निरूपितः। अयं कल्पः वाक्यभेदरूपदूषणग्रस्तः इत्याह वाक्ये इति। वाक्यलक्षणाम् अङ्गीकृत्य एकवाक्यत्वे सम्भवति इति दूषणम्। वाक्यभेदः भवति, एकवाक्यत्वे सम्भवति इत्यन्तः सिद्धान्तः। परमते दूषणमस्ति वाक्यभेदस्य अन्याय्यत्वादिति। एकवाक्यत्वे सम्भवति सति वाक्यभेदस्य अन्याय्यत्वात्। अस्माभिस्तु एकवाक्यत्वं प्रतिपाद्यते, भवद्भिस्तु सः अंशः न प्रतिपाद्यते इत्यत्र वाक्यभेदः भवतां स्यादेव इत्येवम् अंशः। पुनः पूर्वपक्षे पर्यनुयुङ्क्ते न चेति। पुनः शङ्का अस्ति, न च अस्मदुक्तरीत्या इत्यादि शङ्का अस्ति। अस्मच्छब्देन पूर्वपक्षिणः ग्रहणः। अस्मदुक्तरीत्या नाम पूर्वपक्षुक्तरीत्यर्थः। स हि पदे लक्षणां स्वीकृत्य लक्ष्यार्थस्य अध्याहृताख्यातार्थे अन्वयः न विधौ इति खलु प्रतिपादितवान्। तदुपरि वाक्यभेददूषणं दत्तवान् सिद्धान्ती। पूर्वपक्षी तं दोषम् इदानीं परिहरति। कथमस्ति पूर्वं स्थितिः इति चेत् पदे एव लक्षणा स्वीकृता पूर्वपक्षिणा, पदे एव गौणीगर्भां लक्षणां स्वीकृत्य लक्ष्यार्थस्य गौणीगर्भलक्ष्यार्थस्य लक्षणा प्रयुक्तस्य अर्थस्य अध्याहृत अस्त्याख्यातार्थे अन्वयः प्रतिपादितः। विधौ अन्वयो नास्ति इत्यपि उक्तम्। तदुपरि सिद्धान्तिना किं दूषणमभीतमिति चेत् वाक्यभेदरूपदोषः अपादितः। तदुपरि वाक्यभेददूषणं दत्तवान् सिद्धान्ति। भवन्मते वाक्यभेदः स्यादित्येवम्। पूर्वपक्षी तं वाक्यभेदं वारयति, तं दोषमिदानीं परिहरति। वाक्यभेदरूपदोषः यः पूर्वपक्षिणः उपरि सिद्धान्तेन आक्षिप्तः आसीत्, सः दोषः पूर्वपक्षिणा इदानीं वार्यते। पश्य मृगो धावति इति। मृगस्य भावनायां स्वनिष्ठकर्तृत्वनिरूपकतासम्बन्धेनान्वये तादृशभावनायाः कर्मतासम्बन्धेन दर्शनभावनायामन्वयः स्वीकृतः तद्वदित्यर्थः। पश्य मृगः धावति। मृगः धावति इत्यत्र प्रथमान्तार्थस्य मृगस्य धावनभावनायां स्वनिष्ठकर्तृत्वनिरूपकतासम्बन्धेन अन्वयः। वस्तुतः तत्र प्रथमायाः अर्थः कर्तृत्वं। मृगः कर्तृत्वे अन्वयति, मृगनिष्ठं कर्तृत्वमिति जातं। तच्च कर्तृत्वं निरूपकतासम्बन्धेन कृतो अन्वयति इत्येव उचितम्। अस्तु, मृगस्य अयमेव अर्थः, लेखनकाले तु तथा लिखितम् इत्येवम्। स्वनिष्ठकर्तृत्वनिरूपकतासम्बन्धेन अन्वयः मृगस्य तथा अन्वयः अस्ति। तादृशभावनायाः भावनकर्मिकायाः मृगकर्तृकायाः भावनायाः धावति इति भावनायाः कर्मतासम्बन्धेन दर्शनभावनायाम् अन्वयः। पश्य इत्यत्र दर्शनं धात्वर्थः। तादृशदर्शनकर्णिकायाः भावनायाः कर्माकाङ्क्षायाम् एतदन्वेति। धावनकृतिरन्वेति इति। अतः दर्शनभावनायाम् अन्वयः स्वीकृतः। तद् यथा तत्र अङ्गीकृतः आख्यातद्वयमस्ति, भिन्नं भिन्नं वाक्यं। तथापि यथा एकवाक्यत्वं भिन्नवाक्यत्वं नेष्यते, तत्र एकवाक्यत्वं यथा अङ्गीकृतं तद्वदत्रापि एकवाक्यत्वं भवतु इति पूर्वपक्षिणामाशयः। प्रकारतयेति अध्याहृत आख्यातार्थभावनायाः साधयत्यादिविध्यन्वयः प्रकारतयेति भावः। प्रशस्तकर्तृका च या भावना अथवा प्रस्तरनिरूपित आश्रयत्वं, प्रशस्तनिरूपितं यत् सत्ताश्रयत्वं, तादृशसत्ताश्रयत्वसम्बन्धी
अस्ति सम्बन्धे अस्ति प्रस्तरमुत्तरं बर्हिषः साधयति इत्यत्र साधनविधिः इत्येवम्। अतः अध्याहृत आख्यातार्थभावनायाः इति कर्तव्यतादिसम्बन्धेन प्रस्तरमुत्तरं बर्हिषः साधयति इति विधवन्वयः प्रकारतया वक्तुं शक्यते इत्येवम्। एकवाक्यतोपत्तिः अतः लघुभूता मदुक्तसरणिरेव युक्त इति भावः। पूर्वपक्षी सर्वस्य अन्वे एकवाक्यतो उपपत्तिः एकवाक्यता मयापि उपपादयितुं शक्यते इति पूर्वपक्षिणाम् अभिप्रायः। अतः लघुभूता मदुक्तसरणिरेव युक्त इति भावः। तन्मतं दोषयति आख्यातार्थस्य इति। भावप्रधानमाख्यातमिति स्मृतेः सङ्कोचे प्रमाणाभावादाः मुख्यविशेष्यकत्वे इति मुख्यविशेषक इति आख्यातार्थस्य मुख्यविशेष्यत्वव्युत्पत्तिभङ्गभयेन इत्येवमस्ति। अतः भावप्रधानमाख्यातमिति स्मृत्या मुख्यविशेषत्वं पूर्वं साधितमस्ति। अग्रे च विशेषतः व्यवस्थाप्यते। पूर्वं दिङ्मात्रेण उक्तं। तस्य सद्भावात् आख्यातार्थस्य मुख्यविशेषत्वम् अङ्गीकर्तव्यम्। तत्र स्योनन्ते सदनं करोमि इति दृष्टान्तः उक्तः। तत्र अर्थः स्योनन्ते सदनं कृणोमि घृतस्य धारणासु शैवं कल्पयामि तस्मिन् सीतामृते प्रतितिष्ठा व्रीहीणां मेधसुमनस्य मानः इति अयं मन्त्रः अस्ति। अत्र कः अर्थः? हे पुरोडाश स्योनं सुखहेतुं स्योनन्ते सदनं कृणोमि इत्यस्ति। कृणोमि करोमि पाठभेदः अस्ति। शाखाभेदेन पाठभेदः अस्ति। अस्तु स्योनं सुखहेतुं सदनं करोमि। स्योनम् इत्यस्य सुखहेतुम् इत्यर्थः। सुखहेतुभूतं सदनं करोमि। भवताम् आसादनं कथं सम्पादयामि? यथा भवतां सुखं स्यात् उपवेशने सति सुखं स्यात् तथा आसादनं सम्पादयामि इत्यर्थः। घृतस्य धारया सुषेवं कल्पयामि। घृतस्य धारया सुषेवं सुखशयनयोग्यं कल्पयामि। सैव अर्थः। कथम् अहं सदनं करोमि? स्योनं सदनं करोमि घृतस्य धारया एवं सुषेवं कल्पयामि। यथा शयनयोग्यं भवान् तत्र शयते चेत् यथा सुखं स्यात् तद्वदहं करोमि। तस्मिन् सीद तस्मिन् सदने सीद। पूर्वं यत् सदनं मया कृतं भवान् तस्मिन् सीद तस्मिन् सदने सीद इत्येवं। व्रीहीणां मेध सुमनस्य मानः। हे व्रीहीणां मेध सारभूतः सुमनस्य मानः प्रीयमाणः सन् अमृते प्रतितिष्ठ अमृते मरणरहिते तस्मिन् प्रतितिष्ठ तस्मिन् उपविशतु इत्यर्थः इति सामान्यतः मन्त्रस्य अर्थः। अत्र कृणोमि सीद प्रतितिष्ठ अनेकाख्यातानां सत्त्वा नैकवाक्यत्वम् इति सर्वसम्मतं तद् इति अनेकानि आख्यातानि अत्र आख्यातानि वर्तन्ते। एकवाक्यत्वव्यवहारः यथा नास्ति तद्वदत्रापि एकवाक्यत्वव्यवहारः नोपपद्यते इति भावः। विपक्षे बाधकमाह अन्यथेति। अन्यथा सर्वेषाम् एकवाक्यत्वं स्यादित्येवम्। पर्याजाद्यङ्गभावनायाः अपि इत्यादि। विपक्षे बाधकमाह अन्यथेति भावप्रधानमिति स्मृतेः सङ्कोचेन एकाख्यातार्थस्य विध्यादावन्वयेन एकवाक्यत्वाङ्गीकारे इत्यर्थः। स्मृतेः सङ्कोचमङ्गीकृत्य एकाख्यातार्थस्य विधौ प्रकारतर अन्यत्र प्रकारतर अन्वयः यदि स्वीकृत्य अन्वयं स्वीकृत्य एकवाक्यत्वम् इत्युच्यते तर्हि एवमभिप्रायः। अन्यथा इत्यस्य प्रयाजाद्यङ्गभावनायाः अपि प्रधानैकवाक्यत्वं स्यादित्येवम् अग्रे दूषणमुक्तमस्ति। तत्र आशयः उच्यते अयमर्थः द्वयोः पदसमुदाययोः अबाधित अन्वयबोधजनकत्वेन लब्धवाक्यव्यपदेशयोः यदेकवाक्यत्वं तद्वाक्यैकवाक्यत्वम्। तत्र वाक्यैकवाक्यत्वं नाम किम् इत्येवं निरूप्य अग्रे विवरणं क्रियते। द्वयोः पदसमुदाययोः पदसमुदायद्वयमस्ति। यथा यजमानः प्रस्तरः प्रस्तरमुत्तरं बर्हिषः साधयति इत्येवं पदसमुदायद्वयमस्ति। अबाधितान्वयबोधजनकत्वेन लब्धवाक्यव्यपदेशयोः तत्र अबाधित अर्थबोधजनकत्वं नास्ति। बाधितार्थ न अबाधित अन्वयबोधजनकत्वं वर्तते इति। अबाधित अन्वयबोधजनकत्वं वर्तते नाम बाधितान्वयबोधजनकत्वं नास्ति। यजमानः प्रस्तरः इत्यादौ गौणीगर्भलक्षणः स्वीक्रियते चेत् अबाधितान्वयबोधजनकत्वम् अस्ति इति कृत्वा लब्धवाक्यव्यपदेशयोः अबाधितान्वयबोधजनकत्वेन नाम तादृशजनकत्वम् अस्ति इति कृत्वा
एकस्य एकस्य समुदायस्य वाक्यत्वम् इति व्यपदेशो लब्धः इत्येवं वाक्यत्वमिति व्यपदेशः युक्तः इत्यभिप्रायः। अतः लब्धवाक्यव्यपदेशयोः यदेकवाक्यत्वं स्वीक्रियते पृथक् पृथक् वाक्यत्वव्यपदेशः अस्ति चेदप्याकाङ्क्षानुरोधेन यदेकवाक्यत्वं स्वीक्रियते तद्वाक्यैकवाक्यत्वमित्यर्थः। एतदेव प्रयाजाद्यङ्गवाक्याधिकारवाक्ययोः सम्भवति। वाक्यैकवाक्यत्वं को भवति समिधो यजति इति प्रयाजाद्यङ्गवाक्यस्य दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति अधिकारवाक्यस्य च मध्ये सम्भवति एकवाक्यत्वं सम्भवति। कथं प्रयाजादिवाक्येषु फल अश्रवणेऽपि विधेः इष्टभाविकत्वानुरोधेन सामान्यतः किञ्चिदिष्टोद्देशेन प्रयाजादिविधायकतया जनितशाब्दबोधान्यपि तद्वाक्यानि फलान्तरकल्पनाभिय फलविशेषसाकाङ्क्षाणि अपि प्रधानविध्येकवाक्यतां भजन्ते। प्रयाजादिवाक्यानि समिधो यजति तनूनपातं यजति इत्यादीनि वाक्यानि फल अश्रवणेऽपि तत्र फलं किम् उद्देश्यं किम् इत्यादिकं किमपि न श्रुतमस्ति। तथापि विधेः इष्टभाविकत्वानुरोधेन विधिः अस्ति तर्हि विधेः इष्टभाविकत्वस्वाभाव्यात् सामान्यतः एव किञ्चित् इष्टमस्ति इत्युन्नीयते। अतः आक्षेपादेव इष्टं किञ्चिदस्ति इति लभ्यते। विशेषः न ज्ञायते चेदपि सामान्यतः किञ्चित् अस्ति इत्येव। अतः विधेः इष्टभाविकत्वानुरोधेन सामान्यतः किञ्चिदिष्टोद्देशेन प्रयाजादिविधायकतया किञ्चिदिष्टं स्यादित्येवम् उन्नीय तदुद्देशेन अत्र प्रयाजः विधीयमानः अस्ति इत्येवम्। अतः जनितशाब्द तादृशप्रयाजादिविधायकतया जनितशाब्दबोधान्यपि तद्वाक्यानि शाब्दबोधं सम्पादयन्ति वाक्यानि। तत्र आकाङ्क्षा अस्ति सत्यम् आकाङ्क्षां सत्यं किञ्चित् आक्षिप्य समाधीयते यतोहि पदमेव नास्ति तत्र। अतः जनितशाब्दबोधान्यपि तद्वाक्यानि फलान्तरकल्पनाभिया फलान्तरं तावत् तत्र कल्पनीयं भवति अधिकं विषुजिदादिन्यायेन वा फलान्तरम् अथवा रात्रिसत्रन्यायेन वा फलान्तरं कल्पनीयम्। अतः तादृशफलान्तरकल्पनापेक्षया फलविशेषसाकाङ्क्षाणि अपि प्रधानविध्येकवाक्यतां भजन्ते इति दृष्टं। प्रधानविधिना सह एकवाक्यत्वं स्वीक्रियते। प्रधानवाक्यमपि इदानीम् एवं रीत्या अर्थवादवाक्यस्य सापेक्षता अस्ति इति दृष्टम्। अग्रे प्रधानवाक्यमपि यागेन स्वर्गं भावयेत् कथम् इत्याकाङ्क्षया प्रकारविशेषसाकाङ्क्षम् इत्थमंशपूरक अङ्गवाक्यैकवाक्यतां भजते। प्रधानवाक्यस्यापि अपेक्षा अस्ति। कथं ज्योतिष्टोमयागेन स्वर्गं भावयेदित्यर्थः लब्धः कथम् अनेन यागेन स्वर्गः लम्भनीयः इति कथमित्याकाङ्क्षा अस्ति। अतः प्रकारविशेषाकाङ्क्षायाम् इत्थम् इत्यंशपूरक अङ्गवाक्य एकवाक्यतायाः अपेक्षा अस्ति इति एकवाक्यतां भजते। एष च अर्थः प्रकरणाधिकरणे श्रीपार्थसारथमिश्रैः प्रदर्शितः। प्रकरणाधिकरणे यतोहि प्रकरण अधिकरणे अयं विषयः प्रकरणात् एतत् वाक्यादिकल्पनम् इत्यस्मिन् स्थले अयं विचारः उच्यते। भवदुक्तरीत्याश्रयणे अङ्गभावनायाः अपि इतिकर्तव्यतासम्बन्धेन प्रधानभावनान्वयस्य दुर्वारतया सर्वस्याप्येकवाक्यता प्रसज्येत। इदानीम् आख्यातद्वयमस्ति चेदपि आकाङ्क्षानुरोधेन परस्परम् एकवाक्यता इति पृथक् वाक्यत्वव्यपदेशः नास्ति इत्येतद् उच्यते। तर्हि अङ्गभावनायाः अपि इतिकर्तव्यतासम्बन्धेन प्रधानभावनायाम् अन्वयः स्यात्। तत्रापि एकवाक्यता स्यादेव। एकवाक्यत्वम् इष्यते वाक्यैकवाक्यत्वमस्ति पृथक् वाक्यत्वव्यपदेशो न स्यादित्यत्र तात्पर्यं। सा तु अनिष्टा इति तदाह प्रधानभावनान्वयापत्तेन सर्वस्यापि दर्शपूर्णमासाभ्यां सर्वकामो यजेत समिधो यजति तनूनपातं यजति इडो यजति बर्हिर्यजति स्वाहाकारं यजति इत्यादीनि यावन्ति तत्र वाक्यानि वर्तन्ते तेषां सर्वेषाम् इत्यर्थः। इत्यादेः प्रयाजादिवाक्यसहितस्य सर्वस्यापि वाक्यकदम्बस्य कदम्बो नाम समुदायः एवं सर्वेषाम् अत्र इदं स्यात् एकवाक्यता स्यात् इत्येवम्। तथा यस्मात् सिद्धान्ते न स्वीक्रियते प्रकृतेपि तथा अङ्गीकर्तुं न शक्यते इत्यभिप्रायः। तर्हि पश्यमृगो धावति इत्यत्र का गतिः। अत्र इदानीम् एकवाक्यत्वम् इष्यते किल लोकानुरोधेनैव इति अत्र उच्यते पश्यमृगो धावति पश्यमृगः इति। दृशे सकर्मकत्वादाह कर्मान्वयं विना। अत्र दृशिर्धातुः दृशिर्प्रेक्षणे
तस्य धातोः सकर्मकत्वमस्ति यावत्पर्यन्तं कर्मान्वयः न भवति सः साकाङ्क्षः सन् शाब्दबोधमेव न जनयति। शाब्दबोधश्च निराकाङ्क्षप्रतिपत्तिरूपः तादृशप्रतिपत्तिर्न जायते इत्येव। अतः दृशेः सकर्मकत्वात् आह कर्मान्वयं विना कर्मान्तरस्य अनुपादानादाह धावनभावनाय वस्तु किञ्चित् अध्याह्रियताम् अत्र किञ्चित् नास्ति इति चेत् धावनभावना एव अस्ति। अतः धावनभावनायाः एव कर्मत्वेन तस्य अन्वयः स्वीक्रियते योग्यताप्यस्ति समीपेपि वर्तते इत्येव। ननु एवम् एतादृशी रीतिः प्रकृतेऽपि स्वीक्रियताम् इत्यतः नहि। तर्हि तत्र कर्माकाङ्क्षायां सत्यां यथा धावनभावनायाः कर्मत्वेन अन्वयः स्वीकृतः पश्य मृगो धावति इत्यस्मिन् स्थले तद्वदत्रापि भवतु इति चेत् न हि कर्मान्वयं विना शाब्दबोध अपर्यवसानवत् इतरकारकान्वयं विना तदपर्यवसानम् इत्येवम् तद्वदत्र नास्ति। तदपर्यवसानं शाब्दबोध अपर्यवसानं नास्ति पर्यवसानमेव भवति। यदि तत्रापि शाब्दबोधस्य अपर्यवसानत्वम् इत्यदि उच्यते शाब्दबोधस्य अपर्यवसानम् इति उच्यते अन्यथा अतिप्रसङ्गः स्यादित्याह वाक्यमात्रस्य साकाङ्क्षत्वम् आपद्येत। पूर्वपक्षिणः मतदूषणम् उपसंहरन् स्वसिद्धान्तं निगमयति तस्मादिति निरुक्तदोषसद्भावादित्यर्थः। तस्मात् यजमानपदमात्रे प्राशस्त्यलक्षणाम् अङ्गीकृत्य अध्याहृताख्यातार्थ अन्वयाङ्गीकारे वाक्यभेदापत्तिरस्तीति कृत्वा वाक्यलक्षणा स्वीक्रियते। परमतमनुवदति यजमानपदमात्रेति मात्रग्रहणं वाक्यव्यावृत्यर्थं तत्र दोषं प्रदर्शयति वाक्यभेदापत्तेः इति दर्शयति वाक्ये एव लक्षण इत्येवं रूपेण अत्र अंशः निरूपितः। उत्तरकाले विध्यर्थवादयोः अपि क्वचित् अस्माभिः एकवाक्यता स्वीकर्तुं शक्यते वाक्यैकवाक्यता स्वीकर्तुं शक्यते इत्यंशः इदानीं सम्प्रति निरूप्यते। वस्तुतस्तु आख्यातद्वयसत्त्वे वाक्यभेदस्य अदोषत्वेन वाक्यलक्षणायां प्रमाणाभावः। यदि यत्र आख्यातद्वयमस्ति तत्र वाक्यभेदः दोषाय न भवति। पूर्वं किमुक्तं वाक्यभेदापत्तेः इत्येवम् उक्तं। तत्र वाक्यभेदः दोषापादकः एव न भवति। तत्र वाक्यभेदः द्विविधः दोषापादकः वाक्यभेदः अन्यः वस्तुतः वाक्यभेदः अन्यः इत्येवं। प्रकृते इदानीं वास्तविकः वाक्यभेदः आख्यातद्वयप्रयुक्तः अस्ति। आख्यातद्वयप्रयुक्तः वाक्यभेदः दोषापादको न भवति। अतः अदोषत्वेन वाक्यलक्षणायां प्रमाणाभावः। अतः वाक्ये लक्षणा स्वीक्रियते इत्यादि अत्र अपेक्षा नास्ति। तेन यजमानः प्रस्तरः इत्यादौ वाक्यैकवाक्यत्वेपि न काचित् क्षतिः। अत्र वाक्यैकवाक्यता अपि स्वीकर्तुं शक्यते पूर्वोक्तरीत्या अत्र स्वीकर्तुं शक्यते। यद्येवमुच्यते अन्यत्रापि एवमेव स्यात् वाक्यैकवाक्यता स्यात् तथा सति श्रमः भवेत् किल इत्येवं शङ्का। न चैवं जर्तिलजवाग्वावा जुहुयात् इत्यादावपि प्राशस्त्यलक्षणया पयोहोमविध्येकवाक्यता अनापत्तेः भिन्नवाक्यतापत्तिः। जर्तिलजवाग्वा वा जुहुयात् इत्यस्ति। जर्तिलजवागुः नाम अरण्ये विद्यमानः धान्यविशेषः। जर्तिलमिति धान्यविशेषः अरण्ये उत्पत्स्यमानाः तिलाः तेन सम्पादितः यवागुपदार्थः। यवागुः इति अधिकजलसहिततया ओदनं ईषद् भविष्यति गञ्जी इति सामान्यतः उच्यते। तादृशजर्तिलयवाग्वा वा जुहुयात् गवीधुकयवाग्वा वा जुहुयात् इत्येवं रूपेण अनेकानि तत्र वाक्यानि वर्तन्ते। तत्रापि प्राशस्त्यलक्षणया पयोहोमविध्येकवाक्यता नापत्तेः भिन्नवाक्यतापत्तिः। तत्रापि प्राशस्त्यं लक्षयित्वा प्राशस्त्यं वाक्येन प्राशस्त्यं लक्षयित्वा पयोहोमविध्येकवाक्यता इष्यते तन्न स्यात् भिन्नवाक्यत्वं स्यात्। अस्तु भिन्नवाक्यत्वं भवतु इति चेत् कः श्रमः इति चेत् जर्तिलयवाग्वाः पुनः विधानमित्येवम् आपद्येत। जर्तिलयवाग्वाः होमोद्देशेन विधानं गवीधुकयवाग्वाव होमोद्देशेन विधानम् इत्येवम् आपद्येत तन्नेष्यते। अत्र पयोमात्रस्य विधिः इष्यते अतः एतेषां भिन्नवाक्यत्वे तदापद्येत। अतः भिन्नवाक्यत्वं नेष्यते इति भावः तत्र उच्यते शङ्का। तत्रापि एवं भिन्नवाक्यत्वं स्यात् अत्र आख्यातद्वयं भिन्नं भिन्नमस्ति इति
उच्यते तत्र वाशब्देन एकवाक्यत्वं प्रतीते। जर्तिलजवाग्वा वा जुहुयात् वा इत्यनेन अन्यत् किम् अस्ति इत्येवं जिज्ञासा भवति। अतः गवीधुकजवाग्वा वा जुहुयात् इति तत्र एकवाक्यत्वं वाशब्देन प्रतीयते इति वक्तुं शक्यते। अतः तत्र पूर्वोक्तन्यायस्तत्र न भवति। तत्र वाक्यैकवाक्यता नास्ति इत्येवम्। एकं वृणीते इत्यादौ स्थलान्तरमपि प्रदर्श्यते। एकं वृणीते इत्यादावपि विधायकतया भिन्नवाक्यत्वस्य विकल्पापादकतया अनुपपत्तेः अगत्य वाक्ये प्राशस्त्यलक्षणयापि एकवाक्यत्वाङ्गीकरणम्। अत्र आर्षेयं वृणीते, एकं वृणीते, द्वौ वृणीते, त्रीन् वृणीते इत्यादीनि वाक्यानि वर्तन्ते। तत्र मीमांसकानां जैमिनिप्रभृतीनाम् अयमाशयः त्रीन् वृणीते इति विधिः, अन्यः सर्वोऽप्यर्थवादः इति। त्रीन् वृणीते इति विधिः, अतः इत्यादावपि विधायकतया भिन्नवाक्यत्वम् इति स्वीक्रियते। एकं वृणीते, द्वौ वृणीते इत्येतेषां विधायकत्वम् इत्यङ्गीक्रियेत, तर्हि भिन्नवाक्यत्वं स्यात्। तथा सति कः श्रमः? विकल्पः तत्र आपद्येत। भिन्नवाक्यत्वे सति विकल्पः आपद्येत, अतः अनुपपत्तेः, भिन्नवाक्यत्वस्य अनुपपत्तेः। किमर्थं? विकल्पापादकतया। अत्र एकं वृणीते इत्यादौ भिन्नं वाक्यमिति स्वीक्रियते, विधायकत्वं स्यात्, तथा सति विकल्पः स्यात्, अतः इदं नेष्यते, भिन्नवाक्यत्वं नेष्यते। अगत्य वाक्ये प्राशस्त्यलक्षणयापि वाक्ये प्राशस्त्यं लक्षयित्वा एकवाक्यत्वं तत्र स्वीक्रियते। अतः स्थलद्वयं प्रदर्शितं। वाक्ये लक्षण एतेषु स्थलेषु स्वीक्रियते। जर्तिलजवाग्वा वा जुहुयादिति वा स्थलं भवतु, अथवा एकं वृणीते इति वा स्थलं भवतु, एकत्र वाशब्देन एकवाक्यत्वं प्रतीयते। अपरत्र यदि एकवाक्यत्वं न स्वीक्रियते, विकल्पादि तत्र विधिः स्यात्, तथा सति विकल्पः इत्यादिकं स्यात्, तस्य अपेक्षा नास्ति इत्येवम् अर्थः। न हि तत्र यजमानः प्रस्तरः इतिवद् एकस्मिन् पदे लक्षणाम् अङ्गीकृत्य लक्षितप्राशस्त्यस्य इतरपदार्थे अन्वयः सम्भवति, अतस्तत्र वाक्ये एव लक्षणं। तत्र पूर्वोक्तरीतिर्न घटते। यजमानः प्रस्तरः इत्यादौ या रीतिरुक्ता, एकस्य पदस्यैव प्राशस्त्यलक्षणां स्वीकृत्य लक्षितस्य प्राशस्त्यस्य एतत् अध्याहृत अस्त्याख्यातार्थे अन्वयं स्वीकृत्य प्रशस्तः प्रस्तरः इत्यर्थः यथा सम्पादयितुं शक्यते, सा रीतिरत्र आश्रयितुं न शक्यते। किमर्थं? तद्वदत्र एकेन पदेन लक्षणा इत्यादि वक्तुं न शक्यते। अतः वाक्ये एव तत्र लक्षणा स्वीकर्तव्या भवति इति भावः। वाक्ये एव लक्षणा स्वीक्रियते एतेषु स्थलेषु। इदानीं व्याख्यानं। वस्तुतस्तु यजमानः प्रस्तरः इत्यादौ पदलक्षणया वाक्यैकवाक्यतया अन्वयः। इयमपि रीतिः न सर्वत्र, किन्तु समनन्तरवक्ष्यमाणरीत्या व्यवस्थिता इति प्रतिपादयति वस्तुतस्तु इति। पूर्वपक्षिणा उक्तं यजमानः प्रस्तरः इत्यादौपि पदे एव लक्षणां स्वीकृत्य वाक्यैकवाक्यतया विधिना सह अन्वयः भवतु इति तदिष्यते इत्येवं। सर्वत्र इष्यते वा इति चेत् सर्वत्र न भवति। इयमपि रीतिः न सर्वत्र, किन्तु समनन्तरवक्ष्यमाणरीत्या व्यवस्थित इति। समनन्तरवक्ष्यमाणरीतिर्नाम अत्र एवमुच्यते तेन इत्येवं, यत्र तु इत्यनेन स्थितिद्वयं निरूप्यते। अत्र एका स्थितिः, अनन्तरम् अपरा स्थितिरित्येवं स्थितिद्वयं तावत् तत्र निरूप्यते। काचन व्यवस्था प्रतिपाद्यते, तादृशव्यवस्था अस्ति। अतः तद्वक्तुं वस्तुतस्तु इति पक्षः। न चैवमिति अयमर्थः। न चैवं जर्तिलजवाग्वा इत्यादि। तैत्तिरीयसंहितायां पञ्चमकाण्डे चतुर्थप्रश्ने अग्नौ श्रुतं। पञ्चमकाण्डस्य चतुर्थप्रश्नस्य अग्निनिरूपणावसरे यद् ग्राम्याणां पशूनां पयसा जुहुयात् ग्राम्यान् पशून् छुचार्पयेत्, यद्यारण्यान् आरण्यानाम् आरण्यान्। यदि ग्राम्याणां पशूनां पयसा जुहुयात्, ग्राम्याः पशवः ये वर्तन्ते, तेषां गवादरः, तेषां पशूनां यदि पयसा होमः क्रियते, शतरुद्रीयहोमः, चरमेष्टकायां शतरुद्रीयहोमः यदि क्रियते, तर्हि ग्राम्यान् पशून् छुचार्पयेत्। ग्राम्याः ये पशवः वर्तन्ते, तेषां तत्र शोकः स्यात्। शुचा अर्पये नाम शोकसम्पादनं स्यात्, शोकसम्पादनं कृतं स्यात्। यद्यारण्यानां पशूनां पयसा जुहुयात्, आरण्यान् पशून् शुचा अर्पयेत्, शोकसम्पादनं कृतं स्यात् इत्येवम्।
अतः उच्यते जर्तिलयवाग्वावा जुहुयात् गवीधुकयवाग्वावा। अतः जर्तिलस्य यवागुं सम्पाद्य होमः कर्तव्यः अथवा गवीधुकयवागुं सम्पाद्य होमः कर्तव्यः। तथा सति न ग्राम्यान् पशून् हिनस्ति नारण्यान्। ग्राम्यपशोः अपि शोकः न भवति, आरण्यपशोः अपि शोको न भवति इति एकः अंशः। अथो खल्वाहुः अनाहुतिर्वै जर्तिलाश्च गवीधुकाश्च इत्यजक्षीरेण जुहोति। अजाक्षीरेण इति स्यात्, इत्यजक्षीरेण जुहोति। अथो खल्वाहुरनाहुतिर्वै जर्तिलाश्च गवीधुकाश्च। जर्तिलाः गवीधुकाः एते होमयोग्याः न भवन्ति। अनाहुतिः अनर्हाः, आहुतौ अनर्हाः इत्येवमर्थः। अतः अजक्षीरेण जुहोति, अजायाः क्षीरेण होमः कर्तव्यः। आग्नेयी वा एषा यदजा आहुत्यैव जुहोति, न ग्राम्यान् पशून् हिनस्ति नारण्यान्। इयम् अजा कीदृशी अस्ति? आग्नेयी अस्ति, अग्निदेवतासम्बन्धी अस्ति, सम्बन्धिनी अस्ति इति कृत्वा तदाहुत्य होमः क्रियते, पयसा होमः क्रियते चेत् ग्राम्यपशोः हननमपि न भवति, आरण्यपशोः अपि हिंसा न भवति, शोको न भवति, एवञ्च अनाहुतिपदार्थेन होमः कृतः इत्यपि न भवति। अतः सर्वं सुस्थमस्ति इति अजक्षीरेण जुहोति इत्येव विधिः, अन्यः सर्वोऽप्यर्थवादः इत्येव तत्र वक्तव्यम्। अत्र पयसा जुहुयादिति विधिः, तदेव क्षीरेण जुहोति इत्यस्य अजक्षीरेण जुहोति इति स एव विधिः। इतरः सर्वोऽपि तदेकवाक्यतया तद्धोमस्तुत्यर्थवादः। अन्यः सर्वोऽपि यः भागः तदेकवाक्यतया तादृशपयसा यः होमः तस्य स्तुत्यर्थम् अर्थवादः अस्ति। समुदाये लक्षणया पदैकवाक्यतया अन्वयः। समुदाये सर्वं कुतः आरभ्य यद् ग्राम्याणां पशूनां पयस इत्याद्यारभ्य गवीधुकाश्च इत्यादि अनन्तरम् आग्नेयी वा एषा यदज इति सर्वेणापि भागेन किं लक्ष्यते? अयं प्रशस्तः पयसा होमः प्रशस्तः इत्येवम् अंशः लक्ष्यते। अतः अत्र पदैकवाक्यतयैव अन्वयः इष्यते। भवदुक्तरीत्या अवान्तरवाक्यार्थे जाते अनेकाख्यातसत्त्वे वाक्यभेदस्य अदोषत्वात् पयोविध्येकवाक्यता न सिद्ध्यति। भवदुक्तरीतिर्यदि आश्रीयते, भवदुक्तरीतिर्नाम वस्तुतस्तु पक्षोक्तरीत्या आख्यातद्वयसत्त्वे वाक्यभेदस्य अन्यायत्वादिति यः पक्षः उक्तः, तादृशपक्षमाश्रित्य यदि निरूपणं क्रियते तर्हि अवान्तरवाक्यार्थे जाते अत्र गवीधुकयवाग्वावा जुहुजात् जर्तिलयवाग्वावा जुहुयादित्यत्र अनेकानि वाक्यातानि वर्तन्ते इति कृत्वा तत्र अवान्तरवाक्यार्थबोधः स्वीकार्यः एव। तथा सति अनेकाख्यातवत्वमस्ति इति कृत्वा वाक्यभेदस्य अदोषत्वमिति भवता यदि उच्यते तर्हि पयोविध्येकवाक्यता न सिद्ध्यति, पदैकवाक्यता न सिद्ध्यति। तथा च भिन्नवाक्यतापत्तिः इति। अतः वा शब्देन पयोजर्तिलगवीधुकहोमानं विकल्पापत्तिश्च भिन्नवाक्यत्वम् इष्यते इति चेत् तथा सति विकल्पः स्यात्। वा शब्देन पयः जर्तिलधान्यं गवीधुकधान्यमित्येते हि द्रव्यैः यः होमः पृथक् पृथक् तेषां विकल्पः स्यात्। एतेषां द्रव्याणां होमार्थत्वेन विकल्पः स्यात् इत्येवं। तदेतदाह जर्तिलेति। जर्तिलो नाम कः पदार्थः इति चेत् कृष्णतिलाः। कवीधुकाः तृणतण्डुलाः इति, तण्डलाः इति जातं, तण्डुलाः इति भट्टभास्करभाष्ये एवम् उक्तम्। जर्तिलाः अरण्यतिलाः, गवीधुकाः अरण्यगोधूमाः इति माधवः। सायणाचार्यभाष्ये एवम् उपलभ्यते इति। प्राशस्त्यलक्षणया समुदाये तया, समुदाये प्राशस्त्यलक्षणां स्वीकृत्य तया लक्षणया इत्येवम् अर्थः। इति प्राशस्त्यलक्षणम् इत्यादावपि समुदाये समुदाये प्राशस्त्य लक्षयित्वा तया लक्षणया पयोहोमविध्येकवाक्यता अनापत्तेः इत्येवम्। अत्र समुदाये इत्यादि अध्याहारः विशेषः इत्येवम्। पयोहोमेति पयसा जुहोति इत्येतद् एकवाक्यता अनापत्तिः। अजक्षीरेण जुहोति इति तेन सह एकवाक्यता न स्यात्। भवतोक्तरीत्या अध्याहृताख्यातेन अन्वयात् वाक्यार्थसिद्ध्या अन्य अनपेक्षणात् किमर्थम् एकवाक्यता अनापत्तिः? तत्र अजक्षे जुहुयादित्यादि अध्याहृत आख्यातार्थेन अन्वयः स्वीक्रियते, तथा वाक्यार्थसिद्धिरस्ति, इतरसापेक्षता नास्ति, अतः एकवाक्यता न स्यात्। ततः किं स्यादित्यतः वाक्यभेदापत्तिः। वाक्यभेदः स्यात्। अनेकाख्यातसत्त्वे वाक्यभेदस्य अदोषत्वादिति भावः।
वाक्यभेदापत्तिर्नाम अयं दोषापादकः वाक्यभेदो न स्यात् भवन्मते ततः सति विकल्पः स्यादित्येवं तथा च विकल्पापत्तिरित्यत्र तात्पर्यम् अन्ततो गत्वा विकल्पः स्यात् इदं सर्वं तदधिकरणे व्यवस्थापितमस्ति समाधत्ते तत्रेति उदाहृतश्रुतिवाक्ये इत्यर्थः तत्र अस्माभिः पदैकवाक्यतैव स्वीक्रियते इत्येव समाधानम् वा शब्देन इति जर्तिलयवाग्वा वा गवीधुकयवाग्वा वा इति श्रुतिघटकवाशब्देन इत्यर्थः वाशब्देन एकवाक्यत्वं प्रतीयते इत्युक्तं तत्र वाशब्दः को अस्ति इति चेत् जर्तिलयवाग्वा वा जुहुयात् गवीधुकयवाग्वा वा इत्यत्र वाशब्दः अस्ति तादृश वाशब्दानुरोधेन एकवाक्यत्वं प्रतीयते इति वक्तव्यं श्रुतिघटकवाशब्देन इत्यर्थः एकवाक्यत्वप्रतीतेः इति अयमर्थः श्रुतिघटकः वाशब्दः न पयः प्रभृतीनां विकल्पविधायकः तस्य व्रीहियवन्यायादेव सिद्धेः अयं वाशब्दः विकल्पापादकः अस्ति वा एकवाक्यतासम्पादकत्वेन अस्ति वा इति विचारः आचार्यैस्तु वाशब्देन एकवाक्यत्वं प्रतीयते इत्युक्तं वस्तुतः वाशब्देन विकल्पः प्रतीयते किल इति चेत् अयं विकल्पसम्पादको नास्ति वाशब्दः किमर्थं न्यायेनैव सिद्ध्यति व्रीहिभिर्यजेत यवैर्यजेत इति उक्तं चेत् व्रीहियवयोः विकल्पः न्यायेनैव सिद्ध्यति वाशब्दाभावेपि सिद्ध्यति दृष्टार्थानां विकल्पः तुल्यद्वारकत्वे तुल्य उपकारकत्वे दृष्टार्थानां विकल्पः इत्यंशः न्यायसिद्धः एव अस्ति अतः तत्र वाशब्दः विकल्पसम्पादकपरः अस्ति इति वक्तुं न शक्यते अपि तु विषमपि वा भक्षयेत् न तु परान्नं भुञ्जीथाः इतिवत् अन्यविधानतात्पर्यकः एव विषमपि वा भक्षयेत् अत्र वा भक्षयेत् इत्यनेन विकल्पः न बुध्यते अपि तु न तु परान्नं भुञ्जीथाः परान्ननिषेधे तस्य तात्पर्यम् इत्येवम् अतः अन्यविधानतात्पर्यकः अस्ति विषमपि वा भक्षयेत् तत्र तात्पर्यं नास्ति अपि तु अन्यांशः एव तत्र तात्पर्यविषयीभूतः अस्ति इति यथा उन्नीयते तद्वत् अतः सर्वोऽपि वाक्यसन्दर्भः स्तुतिलक्षणया पयोविध्येकवाक्यतापन्नस्तुत्यर्थः एवञ्च एकवाक्यता अपि लभ्यते तादृशवाशब्दबलादेव इदं समीचीनम् उदाहरणमस्ति विषमपि वा भक्षयेत् न तु परान्नं भुञ्जीथाः वाशब्देन अत्र विकल्पः नैव बुध्यते अपि तु अन्यदेव किञ्चित् विवक्षितमस्ति इति इदं तु अत्यन्तं निकृष्टम् एतदपेक्षया तत् वरम् इत्येवम् परान्नम् अत्यन्तं निकृष्टं तदपेक्षया विषभक्षणं वरम् इत्येवम् अभिप्रायः अतः परान्नभक्षणं न कर्तव्यम् इत्यस्मिन् अंशे एव वाशब्दस्य तात्पर्यमस्ति इति सर्वोऽपि वाक्यसन्दर्भः स्तुतिलक्षणया पयोविध्येकवाक्यतापन्नः स्तुत्यर्थः एव एवञ्च एकवाक्यता अपि लभ्यते अतः एव जर्तिलयवाग्वा वा जुहुयादिति न विधिः वाशब्देन तस्य प्रतिबद्धत्वात् अन्यांशे तात्पर्यमस्ति चेत् एतस्मिन् अंशे तात्पर्यमेव नास्ति तर्हि तत्र विधिः इति वक्तुं न शक्यते यद्यपि अपूर्व अंशबोधकत्वमिति भाति तथापि अयं न विधिः वाशब्देन विधेः प्रतिबन्धः वर्तते अतः सोऽपि पशुनिन्दाद्वारेण पयः प्रशंसार्थः एव पशोः निन्दाद्वारेण आदृशपशु ग्राम्यपशोः पयसा वा अरण्यपशोः पयसा वा होमः क्रियते चेत् तेषाम् एतद्भवति अतः पशुद्रव्यम् अत्र न ग्राह्यं सामान्यतः अन्यत् आरण्यपशोर्वा ग्राम्यपशोर्वा तदपेक्षया जर्तिलयवाग्वादिकं समीचीनं तदपेक्षया अजाक्षीरम् इतोपि समीचीनम् इत्येवम् अभिप्रायः अतः पशुनिन्दाद्वारेण पयः प्रशंसार्थः एव अत एव न हि निन्दान्यायेन पयोविधिस्तुत्यर्था एव सापि निन्दा यं निन्दाया वर्तते सा निषेधसम्बन्धिनी न अपि तु न हि निन्दान्यायेन विधेयसम्बन्धिनी एव अस्ति न हि निन्दा निन्द्यन् निन्दितुं प्रवर्तते अपि तु विधेयं स्तोतुमिति निन्दा निन्द्यस्य निषेध्यस्य निन्दार्थं प्रवर्तते इति निर्बन्धः नास्ति अपि तु विधेयस्य स्तुत्यर्थमपि वक्तुं शक्यते एकस्य स्तुत्यर्थम् अपरस्य निन्दा क्रियते इत्येवम् अत्र च स्तुतिरेवं रूप तर्हि अत्र स्तुतिः कथं भवति इत्यमुच्यते यत् असम्बद्धस्यापि अविधेयस्य स्तुतिः तन्निन्दा सहकृता विधेयस्य प्रशस्ततरत्वं लक्षयति सम्बद्धस्यापि अविधेयस्य स्तुतिः अतः तादृश पशोः वा ग्राम्यपशोर्वा पयसा होमापेक्षया अत्यन्तम् असम्बद्धः यः असम्बद्धः पदार्थः जर्तिलयवागूरूपो वा गवीधुकयवागूरूपो वा
सः युक्तः इत्येवम्। अनेन ग्राम्य आरण्यपशोः पयः दूष्यते। सम्बन्धस्यापि अविधेयस्य स्तुतिः तन्निन्दा सह कृता विधेयस्य तदपेक्षया अजाक्षीरः इतोपि प्रशस्तः इत्येवम्। अजाक्षीरम् इतोपि प्रशस्तम् इत्येवं प्रशस्ततरत्वं लक्षयति। एवञ्च अत्र वाशब्दबलात् समुदाये लक्षणया एकवाक्यतया पयोविधिस्तुत्यर्थत्वं सम्पूर्णस्य सिद्ध्यति इति न दोषः। वाशब्दबलादेव समुदाये लक्षणा सिद्ध्यति एवञ्च एकवाक्यत्वमपि सिद्ध्यति नाम पदैकवाक्यत्वमपि सिद्ध्यति एवञ्च पयोविधिस्तुत्यर्थत्वं समग्रस्य वाक्यस्य लक्षणया सम्पादयितुं शक्यते अतः अत्र वाक्यभेदः न भवति पदैकवाक्यता एव अस्ति इत्येवम् अभिप्रायः अत्र द्योतितः तदुत्तरकाले एकं वृणीते इत्यस्मिन् स्थले कथम् इत्येवम् अंशः निरूप्यते तदग्रिमकक्षायां भवतु नमस्कारः